श्रीसुब्रह्मण्यभुजङ्गम् सदा बालरूपापि विघ्ना दृहन्त्री महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृत्या गणेशाभिदा मे विदत्तां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्यार्दिद्योतते मे मुखानिस्सरन्ति गिरश्चापि चित्रम् मयूरादिरूढं महावाक्यगूढं मनोहारिदेहं महाचित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गतामानवामे भवाम्भोदिपारं गतास्ते तदैव दिव्यञ्जयन्सिन्धुतीरे य आस्ते तमीदे पवित्रं पराशक्तिपुत्रम् यथा ते यन्ति तुङ्गाः तथैवापदः सेवतां मे इतीवोर्मिपङ्क्तीर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम् निवासे नराये नरायेऽधिरूडाः तदा पर्वते राजते ते, ते धिरुडाः इतीवब्रुवन् गन्धशैलाधिरूढाः स देवो मुदे मे सदा शन्मुखोऽस्तु म्भोदितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभाषा लसन्तं जनार्तिहरन्तं श्रयामो गुहन्तं लसत्स्वर्णगेहेन्द्रणां कामदोहे सुमस्तोमसं ख्यमञ्चे समुद्यतसहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् प्रणद्धं सके मञ्जुलेत्यन्तशोण्णे मन मनोहारिलावण्यपीयूषपूर्णे मनशत् पदोमे भवक्लेश तप्तः सदा मोदतां स्कन्दते पाद सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणी मेघलाशोभमानां लसद्देमपठ्येन विद्योतमानां कठिम्भावये स्कन्दते दीप्यमानां पुलिन्देशकन्याघना भोगतुङ्गा स्तनालिङ्गनासक्ता काश्मीर रागम नमस्याम तार कार्ये सर्वदा स्वक्तावने सा क्लिप तदण्डान् स्वलीलादृताण्डान् निरस्ते भषुण्ढान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् शौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदशन् मृगाङ्काय समुद्यन्त एव स्थिताश्चेस्तमन्तात् सदा पूर्णबिम्बाकलङ्कैश्च हीनाः तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यं पुरन्मण्डहासैः सहंसानि चञ्चत् कटाक्षावलिभृङ्गसंघोज्वलानि सुधास्यन्ति बिम्बाधरणिशसूनो तवालोकयेशन्मुखाम्बोरुहानि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्ति शुद्धीक्षणेषु मैशत् कटशास्तकृत्पातितश्चेद् भवेत्ते दया शीलकानां सुताङ्गोद्भवो मेसि जीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जीग्रतेयान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासखरे चारुशक्ति पुरस्तान् ममस्तां परारेस्तनूजा इहाया हि वत्सेतिहस्तान् प्रसार्या हयत्या दशच्छङ्करे मातुरङ्कात् समुत्पत् यतातं श्रयन्तं कुमारं हराश्लीष्टगात्रं भजे बालमूर्तिं सूनो गुहस्कन्दसेना पते शक्तिपाणे मयूराधिरूढा पुलिन्दात्मजाकान्तभक्ति तार्तिहारिन् प्रभोतारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्दीबिन्दीति मां तर्जयत्सु मयूरं समारुह्यमाभैरिति त्वं पुरः शक्तिपानिर्म शीघ्रं प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्यो प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकसिंहवक् श्च दैत्यः ममान्तर्हृदिस्थं मन क्लेशमेकं नहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं नयाचे भवद्भक्तिरोधं सदा क्लिप् बाधं ममादीं धृतं नाशयो मा सुतत्वम् अपस्मारकुष्टक्षयार्षप्रमेह ज्वरोन्मादगुल्मादिरोगं महान्तः पिशाचश्च सर्वे भवत्पत् भूतिं विलोक्य क्षणतारकारे द्रवन्ते दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्छरित्रं करे तस्य कृत्यं वपुस्तस्य प्रत्यं गुहे सन्तुलिना ममाशेषभावाः मुनीना मुतोः नृणां भक्तिभाजाम् अभीष्टा प्रदसन्ति सर्वात्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमान्यं न जाने न जाने कलत्रं सुता बन्धुवर्ग प्रशुर्वा नरो वातनारिगृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगः पक्षिणोधंशकाये च दुष्टाः तथा व्याधयो बाधकाय मदङ्गे भवच्च तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्निता क्रौञ्चशौला जनित्री च पराधं सहेते न किं देवसेनाधिनाथा अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेशा नमः नमःकेकिने शक्तये चापितुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे पुनः पुनस्कन्धमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जया पारदामन् जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जया त्वं सदा मुक्तिदानेशसूनो भुजङ्गाख्यवृत्तेन क्लिप्तं स्तवं यः ति गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्द